ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यम अथ प्रथमो अध्यायः सच्चिदानंद रूपाय विश्वोत्पत्यादि हेतवे तापत्रय विनाशाय श्रीकृष्णाय वयम् नमः। यम प्रव्रजन्तमनुपेतमपेतकृत्यम् द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनम् अभिवाद्य महामतिं कथामृतरसास्वादकुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंसकोटिसूर्यसमप्रभा सूताख्याहि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् माया मोह निराशश्च वैष्णवैः क्रियते कथम्। इह घोरे कलौ प्रायो जीवाश्च असुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद्भविच्छ्रेयः पावनानां च पावनम् कृष्णप्राप्तिकरं शश्वत साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसंपदं प्रयच्छते गुरुः प्रीतो वैकुण्ठं योगिदुर्लभम्। सूत उवाच प्रीतिः शौनकचित्ते ते हय्यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनम्। भक्त्योघवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं तेभि धास्यामि सावधानतया शृणौ। कालव्यालमुखग्रासत्रासनिर्णाशहेतवे श्रीमद्भागवतं शास्त्रं कलौ कीरेण भासितम्। एतस्मादपरं किञ्चिन्मनः शुद्ध्यै न विद्यते जनमान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। शुकं नत्वा वदन् सर्वे स्वकार्यकुशलाः सुराः कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काचः क्व मणिर्महान् ब्रह्मरातो विचार्यैवं तदा देवाञ्जहासः। अभक्तांस्तांश्च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवते वार्तासुराणामपि दुर्लभा। राज्ञो मोक्षं यथा वीक्ष्य स्फुरा धातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत् साधनान्यजः। लघुन्यन्यानि जातानि गौरवीण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवदरूपं शास्त्रं भागवतं कलौ पठनाश्रवणात् सद्यो वैकुण्ठफलदायकं सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुररर्षिणा सप्ताहश्रवणविधेः कुमारैस्तस्य भासितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च विधिश्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं शुकेन मम यत्प्रोक्तं रहः शिष्यं विचार्य च। एकदा हि विशालायां चत्वार ऋषयो मलाः सत्सङ्गार्थसमायाता ददृशुस्तत्र नारदं। कुमारा ऊचुः कथं ब्रह्मन् दीनमुख कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणम्। नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वत्वमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादेषु तीर्थेषु भ्रममाणम् इतस्ततः। नापश्यं कुत्रचिच्छर्म मनः सन्तोषकारकं कलिनाम धर्ममित्रेण धरेयं बाधिताधुना। सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिणो जीवा वराकाः कूटभासिणाः। मन्दाः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः पाखण्डनिरताः सन्तो विरक्ताः सपरिग्रहाः। तरुणी प्रभुता गेहि श्यालको बुद्धिदायकः कन्याविक्रयिणो लोभा दम्पत्तीनां च कल्कनम्।
आश्रमा यवनैरुद्धास्तीर्थानि सरितस्तथा देवता यतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानले नाद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः संभवन्ति कलाविह एवं पश्यन् कलेर्दोषान् पर्यटन्नमनीमहम् यामुनं तट्टपापन्नो यत्र लीला हरेर्भूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निसन्ना खिन्नमानसा वृद्धौ दौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रुषन्ति प्रबोधन्ति रुदति च तयोः पुरः दश दिक्षु निरीक्षन्ति रक्षितारं निजं वपुः वीज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूराद् गतः सोऽहं कौतुकेन तदन्तिकम् मां दृष्ट्वा चोत्थिता बाला विभला चाब्रवीद्वचः बालोवाच भो भोः साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं पर बहुधा तव वाक्येन दुःख शान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतु दर्शनं तदा नारद उवाच कासि त्वं काविमौ चेमा नार्यः काः पद्मलोचनाः वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्याः सरितश्चीमा मतसेवार्थं समागताः तथापि न च मे श्रियः सेवितायाः सुरैरपि इदानीं शृणु मदवार्तां सचित्तस्त्वं तपोधन वार्ता मे वितताप्यस्ति मां श्रुत्वा सुखमावह उत्पन्ना द्रविडी साहं वृद्धिं कर्णाटके गता क्वचित् क्वचित् महाराष्ट्रे गुर्जरी जीर्णतां गता तत्र घोरकलैर्योगात् पाखण्डैः खण्डिताङ्का दुर्बलाहं चिरं याता पुत्राभ्यां सह मन्दताम् वृन्दावनं पुनः प्राप्य नवीनेव सुरूपिणी जाताहं यवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु शयितावत्र सुतौ मे क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतौ वृद्धा विमौ कुतः त्रयाणां सहचारित्वा द्वैपरीत्यं कुतः स्थितं घटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वदयोगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानी नात्मनि पश्यामि सर्वमेतत्त्वानघे न विषादस्त्वया कार्यो हरिः शम्ते करिष्यति सूत उवाच क्षणमात्रेण तं ज्ञात्वा वाक्यमूचे मुनीश्वरः नारद उवाच शृणुस्वावहिता बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते षट्ठ दुष्कर्मकारिणः इह सन्तो विसीदन्ति प्ररिष्यन्ति हय्यसाधवः धत्ते धैर्यं तु यो धीमान् स धीरः पण्डितो अथवा अस्पृश्यावलोकेयं शेषभारकरीधरा वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुगान्धैर्जर्जत्वेन संस्थिता वृन्दावनस्य संयोगाद् पुनस्त्वं तरुणी न वा धन्यं वृन्दावनं तेन भक्तिरनृत्यति यत्र च अत्रेमौ ग्राहका भावान्न जरामपि मुञ्चतः किञ्चिदात्मसुखे नेह प्रसुप्तिर्मन्यते अनयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो हय्यशुचिः कलिः प्रवृत्ते तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणाप्यधर्मः कथमीक्ष्यते इमं मे संशयं छिन्धे त्वद्वाचा सुखितास्म्यहम् नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मुकुन्दो भगवान् क्षमां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजयी राज्ञादीनवच्छरणं गतः न मया मारणीयोऽयं सारङ्ग इव सारभुक् यत्फलं नास्ति तप्सा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातः स्थापितवान्
कलिजानां सुखाय च। कुकर्माचरणात् सारः सर्वतो निर्गतो अधुना पदार्थाः संस्थिता भूमो बीजहीनास्तु सा यथा। विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कर्णलोभेन कथासारस्ततो गतः। अत्युग्र भूरि कर्माणो नास्तिकारौरवा जनाः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः। काम क्रोध महालोभ तृष्णा व्याकुल चेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः। मनसश्चा जया लोभा दम्भात् पाखंड संश्रयात् शास्त्रानभ्यासनाच्चैव ध्यान योग फलं गतम्। पंडितास्तु कलत्रेण रमन्ति महिषा इव पुत्रस्योत्पादेन दक्षा अदक्षा मुक्ति साधने। न हि वैष्णवता कुत्र संप्रदाय पुरः सरा एवं प्रलयतां प्राप्तो वस्तु सारः स्थले स्थले। अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः। तूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक। भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मदभाग्येन समागताः। भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मदभाग्येन समागताः। साधूनां दर्शनं लोके सर्वसिद्धिकरं परम्। जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य। ध्रुवपदमपि यातु यत्कृपातु ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। ॐ नमो भगवते वासुदेवाय।